वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागन्तस्तनूभिः व्यशेम देवहितैर्यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नक्षत्रो परिष्टवेदिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। तत्संयोगाविनिमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः पूर्णं जिगातु भेषजम् तन्नो अस्तु द्विपदे चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमानित्यं विश्वं नारायणं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदवीं विश्वस्यात्मेशरजं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो ध्याता नारायणः परः नारायणपरो ध्याता नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिष्यतः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविं समुदेतं विश्वशम्भुवं परमकोशं प्रतीकाशनं विजयञ्चाव्यरोहम् अधो नित्याविदशान्ते नाम्यामुपरि तिष्ठति बालमालाकुलं आदि विश्वस्यायतनं महत् सन्ततं शिलाभिस्तुतं भक्त्याकोशसन्निभम् तस्यान्तेषु शिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं विश्वाचिर्विश्वतो मुखः सोऽग्रभुक्तिफलं तिष्ठन्नाहारमजरकविः अपना ड्राइंग रूम এখানে আপনাকে উপায় করতে হবে। আচ্ছা জগন্নাথ ভাই একটু ঠাকুরমা স্বামীজি প্রণাম মন্ত্র করুন তারপরে জয়।